अविद्यानामन्तस्तिमिरमिहिरद्वीपनगरी जडानां चैतन्यस्तबकमकरन्दस्रुतिजरी दरिद्राणां चिन्तामणिगुणनिका जन्मजलधौ निमग्नानां दंष्ट्रा मुररिपुवराहस्य भवति त्वदन्यः पाणिभ्यामभयवरदो दैवतगणः त्वमेका नैवासि प्रकटितवराभीत्यभिनया भयात्रातुं दातुं फलमपि च वाञ्छासमधिकं शरण्ये लोकानां तव हि चरणावेव निपुणौ हरिस्त्वामाराध्य प्रणतजनसौभाग्यजननीं पुरानारी भूत्वा पुररिपुमपि क्षोभमनयत् स्मरोऽपि त्वां नत्वा रतिनयनलेह्येन वपुषा मुनीनामप्यन्तः प्रभवति हि मोहाय महतां धनुपौष्पौ मौर्वी मधुकरमयीसिका वसन्तः सामन्तो मलयमरुदायोदनरदः तथाप्येकः सर्वं हिमगिरिसुते कामपि कृपाम् अपाङ्गते लब्ध्वा जगदिदमनङ्गो विजयते क्वणत्काञ्चीधामा करिकलभकुम्भस्तननता परीक्षीणा मध्ये परिणतसरश्चन्द्रवदना धनुर्बाणान् पाशं शृणिमपि दधाना करतलैः पुरस्तादास्तां नः पुरमधितुराहो पुरुषिकां सुधा सिन्धोर्मध्ये सुरविटपि वाटी परिवृते मणिद्वीपे नीपोपवनवति चिन्तामणिगृहे शिवाकारे मञ्चे परमशिवपर्यङ्कनिलयां भजन्ति त्वां धन्याः कतिचन चिदानन्दलहरीं महीमूलाधारे कमपि मणिपूरे हुतवहं स्थितं स्वाधिष्ठाने हृदि मरुतमाकाशमुपरि मनोऽपि भ्रूमध्ये सकलमपि भित्त्वा कुलपदं सहस्रारे पद्मे सहरहसि पत्या विहरसे सुधाधारासारैः चरणयुगलान्तर्विगलितैः प्रपञ्चं सिञ्चन्ति पुनरपि रसाम्नाय महसः अवाप्य स्वां भूमिं भुजगनिभमध्युष्टवलयं स्वमात्मानं कृत्वा स्वपिशिकुलकुण्डे कुहरिणे श्रीकण्ठैः शिवयुवतिभिः पञ्चभिरपि प्रभिन्नाभिः शम्भोर्नवभिरपि मूलप्रकृतिभिः चतुश्चत्वारिंशद्वसुदलकलास्रत्रिवलया त्रिरेकाभिः सार्धं तव शरणकोणाः परिणताः त्वदीयं सौन्दर्यं तुहिनगिरिकन्ये तुलयितुं कवीन्द्राः कल्पन्ते कथमपि विरिञ्चि प्रभृतयः यदा लोकौत्सुक्यादमरललना यान्ति मनसा
तपोभिर्दुष्प्रापामपि गिरिससायुज्य पदवीं नरं वर्षीयांसं नयनविरसं नर्मसुजडं तवापाङ्गलोके पतितमनुधावन्ति सतसः गलद्वेणीबन्धाः कुचकलशविस्रस्तसिचयाः हठात्रुच्यत्काञ्चो विगलितदुकूला युवतयः क्षितौ षट्पञ्चाशद्विसमधिकपञ्चाशदुदके हुतासे द्वाषष्टिश्चतुरधिकपञ्चाशदनिले दिवि द्विषट्त्रिंशन्मनसि च चतुष्षष्टिरिति ये मयूकास्तेषामप्युपरि तव पादाम्बुजयुगं शरज्योत्स्नासुद्धां शशियुतजटाजूटमकुटां वरत्रासत्राणस्फटिकघुटिका पुस्तककरां सकृन्नत्वा नत्वा कथमिव सतां सन्निदधते मधुक्षीरद्राक्षमधुरिमधुरीणाः फणितयः कवीन्द्राणां चेतः कमलवनबालातपरुचिं भजन्ते ये सन्तः कतिचिदरुणामेव भवतीं विरिञ्चि प्रेयस्यास्तरुणतरशृङ्गारलहरी गभीराभिर्वाग्भिर्विदधति सतां रञ्जनममी सवित्रीभिर्वाचां शशिमणिशिलाभङ्गरुचिभिः वसिन्याद्याभिस्त्वां सहजननि संचिन्तयति यः सकर्ता काव्यानां भवति महतां भङ्गिरुचिभिः वचोभिर्वाग्देवी वदनकमला मोदमधुरैः तरुणतरणि श्रीशरणिभिः दिवं सर्वामुर्वीमरुणिमनिमग्नां स्मरति यः भवन्तस्यत्रस्य ध्वनहरिणशालीननयनाः सहोर्वस्यावस्याः कति कति न गीर्वाणगणिकाः ध्यायेद्यो हरमहिचिते मन्मदकलां ससत्यः संक्षोभं नयति वनिता इत्यतिलघु त्रिलोकीमप्यासु भ्रमयति रवीन्दुस्तनयुगम् किरन्ति मङ्गेभ्यः किरणनिकुरुम्बामृतरसं हृदित्वा माधत्ते हिमकरशिलामूर्तिमिव यः ससर्पाणां दर्पं समयति शकुन्ताधिप इव ज्वरप्लुष्टान् दृष्ट्या सुखयति सुधाधारशिरयाः तटिल्लेखा तन्वीं तपनसि वैश्वानरमयीं निषण्णां षण्णामप्युपरि कमलानां तव कलां महापद्माटव्यां महान्तः पश्यन्तो ददति परमानन्दलहरीं भवानि त्वं दासे मयि वितरदृष्टिं सकरुणाम् इति स्तोतुं वाञ्छन् कथयति भवानि त्वमिति यः तदेव त्वं तस्मै दिशसि निजसायुज्य पदवीं मुकुन्द ब्रह्मेन्द्रस्फुटमकुटनीराजितपदां त्वया हृत्वा वामं वपुरपरितृप्तेन मनसा शरीरार्धं शम्भोरपरमपि शङ्के हृतमभूत् यदेतत्त्वद्रूपं सकलमरुणाभं त्रिनयनं कुचाभ्यामानम्रं कुटिलशशिचूडालमकुटं जगत्सूते धाता हरिरवति रुद्रक्षपयते तिरस्कुर्वन्ने तत्स्वमपि वपुरी सस्थिरयति
सदा पूर्वः सर्वं तदिदमनुगृह्णाति च शिवः तव ज्ञामालम्ब्यः क्षणचलितयोर्ब्रूलतिकयोः एवानां त्रिगुणजनितानां तव शिवे भवेत् पूजा पूजा तव चरणयोर्या विरचिता तदा हि त्वत्पादोद्वहनमणिपीठस्य निकटे स्थिता ह्येते सस्वन्मुकुलितकरोतं च मकुटाः विरिञ्चि पञ्चत्वं व्रजति हरिराप्नोति विरतिं विनाशं केनासो भजति धनदो याति निधनं वितन्द्री माहेन्द्री विततिरपि सम्मीलितदृशा महासंहारेऽस्मिन् विहरिति त्वत्पतिरसौ जपो जल्पशिल्पं सकलमपि मुद्रा विरचना गतिः प्रादक्षिण्यक्रमणमसनाद्याहुतिविधिः प्रणामः संवेशः सुखमखिलमात्मार्पणदृशा सपर्या पर्यायस्तव भवतु यन्मे विलसितं सुधामभ्यस्वाच्छप्रतिभयजरामृत्युहरिणीं विपद्यन्ते विश्वे विदिशतमुखाद्यादिविशदः कुराळं यक्षेळं कवलितवतः कालकलना न शम्भोस्तन्मूलं तव जननि ताटङ्कमहिमा परिहरपुरकैटभविदः कठोरे कोटीरे स्खलसि जहि जम्भारिमकुटं प्रणम्रे श्वेते शुभ्रसभमुपयातस्य भवनं भवस्याभ्युत्थाने तव परिजनोक्तिर्विजयते स्वदेहोद्भूताभिर्गृणिभिरणिमाद्याभिरभितः निषेव्ये नित्ये त्वामहमिति सदा भावयति यः किमाश्चर्यं तस्य त्रिनयन समृद्धिं तृणयतः महासंवर्ताग्निर्विरचयति नीराजनविधिं ते तन्त्रं क्षितितलमवातीतरदिदं शिवशक्तिकामः क्षितिरधरविसीतकिरणः स्मरोऽहं सस्सक्रस्तदनु च परामारहरयाः अमीरिल्लेखाभिस्तिसृभिरवसानेषु घटिताः भजन्ते वर्णास्ते तव जननि नामावयवतां स्मरं योनिर्लक्ष्मीं त्रितयमिदमादौ तव मनोः निधायैके नित्ये निरवधि महाभोगरसिकाः भजन्ति त्वां चिन्तामणिगुणनिबद्धाक्षबलयाः शिवाग्नो जुह्वन्तः सुरभिघृतधाराहुतिसतैः शरीरत्वं शम्भोः शशिमिहिरवक्षोरुहयुगं तवात्मानं मन्ये भगवति नवात्मानमनघम् अतः शेषशेषित्रयमुभयसाधारणतया स्थितः सम्बन्धो वां समरसपरानन्दपरयोः मनस्त्वं व्योमत्वं मरुदसि मरुत्सारधिरसि त्वम् आपस्त्वं भूमिस्त्वयि परिणतायां नहि परं त्वमेव स्वात्मानं परिणमयितुं विश्ववपुषा चिदानन्दाकारं शिवयुवति भावेन बिभृशे तवाज्ञाचक्रस्तं तपनससिको परं शम्भुं वन्दे परिमिलितपार्श्वं परचिता यमाराध्यन् भक्त्या रविशसि शुचीनाम विषये निरालोके लोके निवसति हि बालोकभुवने शुद्धस्फटिकविशदं व्योमजनकं शिवं सेवे देवीमपि शिवसमानव्यवसितां ययो कान्त्या यान्त्याः शशिकिरणसारूप्य शरणेः
विदूतान्तर्द्वां ताः विलसति चकोरीव जगति करसिकं भजेऽहं सद्वन्द्वं किमपि महतां मानसचरं यदालापादष्टादशगुणितविद्यापरिणतिः यदा दत्ते दोषाद्गुणमखिलमध्यः पय इवः तव द्वादिष्टाने हुतवहमधिष्ठाय निरतं तमीडे संवर्तं जननि महतीं तां च समयां यदा लोके लोकान् क्रोधकलिते दयाद्राया दृष्टिः शिशिरमुपचारं रचयति तटित्वं त्वं शक्त्यातिमिरपरिपन्दिस्फुरणया स्वरन्नानारत्नाभरणपरिणतेन्द्रधनुषं तव श्यामं मेघं कमपि मणिपूरैकशरणं निषेवे वर्षन्तं हरमिहिरतप्तं त्रिभुवनं तवाधारे मूले सहसमयया लास्यपरया नवात्मानं मन्ये नवरसमहाताण्डवनटम् उभाभ्यामेताभ्यामुदयविधिमुद्दिश्य दयया सनादाभ्यां जनक मज्जगदिदं गतैर्माणिक्यत्वं गगनमणिभिः सान्द्रघटितं किरीटं ते हैमं हिमगिरिसुते कीर्तयति यः सनीडे यच्छायाचूर्णसबलं चन्द्रशकलं धनुसौ नासीरं किमति न निभद्राति धिषणम् यदीयं सौरभ्यं सहजमुपलब्धुं सुमनसो मनस्तस्मिन् मन्ये अटीविटपिनां तनोतु क्षेमं नस्तव वदन सौन्दर्यलहरी परिवाहस्रोतस्सरणिरिव सीमन्तसरणिः वहन्ती सिन्दूरं प्रबलकबरी भारतिमिर द्विषां बृन्दैर्बन्दीकृतमिव नवीनार्ककिरणम् स्वाभाव्यद्दलिकलभस श्रीबिरलकैः त्रेवक्त्रं परिहसति पङ्केरुहरुचिं दरस्मेरे यस्मिन् दशनरुचि किञ्चल्करुचिरे सिगन्धौ माद्यन्ति स्मरदहनचक्षुर्द ललाटं लावण्यद्युतिविमलमाभाति तव यत् द्वितीयं तन्मन्ये मकुटघटितं चन्द्रशकलं विपर्यासन्न्यासादुभयमपि सम्भूय च मिदः सुधालेपस्यूतिः परिणमितिराकाहिमकरः भ्रुवौ भुग्ने किञ्चित् भुवनभयभङ्गव्यसनिनि त्वदीये नेत्राभ्यं मधुकररुचिभ्यां धृतगुणं धनुर्मन्ये सव्येतरकरगृहीतं रतिपतेः प्रकोष्ठे मुष्टौ च स्थगयति निगूढान्तरमुमे त्रयामां तृतीयाते दृष्टिर्दरदलितहेमाम्बुजरुचिः समादत्ते सन्ध्यां दिवसनिशयोरन्तरचरीं कृपाधारा किमपि मधुरा भोगवतिका अवन्ती दृष्टिस्ते बहुनगरविस्तारविजया ध्रुवं तत्तन्नामव्यवहरणयोग्या विजयते कवीनां सन्दर्भस्तबकमकरन्दैकरसिकं कटाक्षव्याक्षेपभ्रमरकलभौ कर्णयुगलम् अमुञ्चन्तौ दृष्ट्वा तव नवरसास्वादतरलौ असूया संसर्गादलिकनयनं किञ्चिदरुणम् शृङ्गारार्द्रतदितरजने कुश्चन परा
सरोषा गङ्गायां गिरिसचरिते विस्मयवती हराहिभ्यो भीता सरसिरुह सौभाग्यजयनी सखीषु स्मेरामयि दृष्टिः सकरुणा गते कर्णाभ्यर्नं गरुत इव पक्ष्माणि ददति पुराम्बेतुश्चित्तप्रसमरसविद्रावणफले इमे नेत्रे गोत्राधरपतिकुलोत्तं सकलिके तव कर्णाकृष्टस्मरसरविलासं कलयतः त्वन्नेत्रत्रितयमिदमीशानदयिते पुनः स्रष्टुं देवा द्रुहिणहरिरुद्रानुपरतान् रजसत्वं बिभ्रत्तम इति गुणानां त्रयमिव पवित्रीकर्तुं नः पशुपतिपराधीनहृदये दयामित्रैर्नेत्रैररुणधवलश्यामरुचिभिः नदः सोढो गङ्गातपनतनयेति ध्रुवमयं त्रयाणां तीर्थानामुपनयसि संवेदमनगम् धरणिधरराजन्यतनये त्वदुन्मेषाज्जातं जगदिदमशेषं प्रलयतः परित्रातुं शङ्के परिहृतनिमेषान्तः तवापर्णे कर्णे जपनयनपैशून्यचकिताः निलीयन्ते तोये नियतमनिमेषा सफरिकाः इयञ्च श्रीरब्धच्छदपुटकवाटं कुवलयं जहाति प्रत्यूषे निशि च सिघटय्य प्रविशति दवीयां संदीनं स्नपय कृपया मामपि शिवे अनेनायं धन्यो भवति न च ते हानिर्यता वने वा हर्म्ये वा समकरनिपातो हिमकरः अराळं ते पाळीयुगलमगराजन्यतनये न केशामादत्ते कुसुमसरकोदण्डकुतुकं तिरश्चीनो यत्र श्रवणपदमुल्लङ्घ्य विलसन् अपाङ्गव्यासङ्गो दिशति सरसन्धानधिषणां स्फुरद्गण्डाभोगप्रतिफलितताटङ्कयुगलं चतुश्चक्रं मन्ये तव मुखमिदं मन्मथरथं यमारुह्य द्रुह्यत्यवनिरदमर्केन्दुचरणं महावीरो मारः प्रमदपतये सज्जितवते पिबन्त्या सर्वाणि श्रवणचुलुकाभ्यामविरलं चमत्कारश्लाघाचलितशिरसा कुण्डलगणो जणत्कारैस्तारैः प्रतिवचनमाचष्ट इव ते वंशध्वजपटे त्वदीयो नेदीयः फलतु फलमस्माकमुचितं वहत्यन्तर्मुक्ताः शिशिरकरनिःश्वासगलितं समृद्ध्या यत्तासां बहिरपि स मुक्तामणिधरः प्रकृत्या रक्तायास्तव सुदति दन्तच्छदरुचेः प्रवक्षे सादृश्यं जनयतु फलं विद्रुमलता न बिम्बं तद्बिम्बप्रतिफलनरागादरुणितं तुलामध्यारोढुं कथमिव न लज्जेत कलया स्मितज्योत्स्नाजालं तव वदनचन्द्रस्य पिबतां चकोराणामासीदतिरसतया चञ्चुजडिमा अतस्ते सीतां सोरमृतलहरीराम्लरुचयः पिबन्ति स्वच्छन्दं निशि निशि भृशं काञ्चिकतया अविश्रान्तं पच्युर्गुणगण कदाम्रेडन जप
जपा पुष्पश्चाया तव जननि जिह्वा जयति सा यदग्रासीनायाः स्फटिकदृशदच्छ विमयी सरस्वत्या मूर्तिः माणिक्यवपुषा रणे जित्वा दैत्या न प्रहृदनिरस्त्रैः कवचिभिः डांसत्रिपुरहर निर्माल्यमिमुखैः विशाखेन्द्रोपेन्द्रैः शशिविसिदकर्पूरशकलाः गायन्ती विविधमपदानं पशुपतेः त्वया चलितशिरसा साधुवचने तदीयैर्माधुर्यैरपलपिततन्त्रीकलरवां निजां वीणां वाणी निचुलयति चोळेन निभृतम् गुणगुणसंख्या प्रतिभुवः विराजन्ते नानाविधमधुररागाकरभुवां त्रयाणां ग्रामाणां स्थितिनियमसीमान इव ते मृणाली मृद्वीनां तव भुजलतानां चतसृणां चतुर्भिः सौन्दर्यं सरजिभवसौस्तिवदनैः नकेभ्यः संत्रस्यन् प्रथममदनादन्दकरिपोः चतुर्णां शीर्षाणां सममभयहस्तार्पणधिया नखानामुद्योतैर्नवनलिनरागं विहसतां कराणां ते कान्तिं कथय कथयामः कदमुमे कयाचिद्वा साम्यं भजतु कलया हन्तकमलं यदि क्रीडा लक्ष्मी चरणतललाक्षारसचणं समं देवि स्कन्दद्विपवदनपीतं स्तनयुगं तवेदं नखेदं हरतु सततं प्रस्नुतमुखं यदा लोक्याशङ्काकुलितहृदयो हासजनकः स्वकुम्भौ हेरम्बः परिमसृतिहस्तेन झटिति अमूते वक्षोजवमृतरसमाणिक्यकुतुपौ न सन्देहस्पन्दो नगपतिपताके मनसि नः पिबन्तौ तौ यस्मादविदितवधूसङ्गरसिकौ कुमारावद्यापि द्विरदवदनक्रौञ्चदळनौ कुम्भप्रकृतिभिः समारब्धा मुक्ता मणिभिरमलां हारलतिकां कुचाभोगो बिम्बादररुचिभिरन्तस्य बलितां प्रतापव्यामिश्रां पुरदमयितुः कीर्तिमिव ते तव स्तन्यं मन्ये धरणिधरकन्ये हृदयतः पयः पारावारः परिवहति सारस्वतमिव दयावृत्या दत्तं द्रविडशिशुरास्वाद्य तव यत् प्रौढानामजनिकमनीयः कवयितां हरक्रोधज्वालावलिभिरवलिढेन वपुषा गभीरे तेनाभिसरसि कृतसङ्गो मनसिजः समुत्तस्थौ तस्मादचलतनये धूमलतिका जनस्तां जानीते तव जननि रोमावलिरिति यदे तत्कालिन्दी तनुतरतरङ्गाकृतिशिवे
कृते मज्जे किञ्चित् जननि तव यद्भाति सुधीयां विमर्धादन्योन्यं कुचकलशयोरन्तरगतं तनुभूतं व्योमप्रविशदिवनाभिं कुहरिणीं स्थिरो गङ्गाः वर्तस्तनमुकुलरोमावलिलता कलावालं कुण्डं कुसुमसरतेजोहुतभुजः रथे लीलागारं किमपि तव नाभिर्गिरिसुते बिलद्वारं सिद्धैर्गिरिसनयनानं गिजयते शनकैस्तृच्यत इव चिरन्ते मज्जस्य त्रुटिततटिनीतीरतरुणा समावस्थासेम्नो भवतु कुशलं शैलतनये कुचौ सद्यस्विध्यत्तटघटितकूर्पासभिदुरौ कषन्तौ दोर्मूले कनककलशाभौ कलयता तव त्रातुं भङ्गादलमिति वलग्नं तनुभुवा त्रिदानद्धं देवी त्रिवळिलवली वल्लिभिरिव गुरुत्वं विस्तारं क्षितिधरपतिः पार्वती निजात् नितम्बादाचिद्वत्त्वयि हरणरूपेण निददे अतस्ते विस्तीर्णो गुरुरयमशेषां वसुमतीं नितम्बप्राग्भारस्थगयति लघुत्वं नयति च करीन्द्राणां सुण्डान् कनककदलीकाण्डपटलीं उभाभ्यामोरुभ्यामुभयमपि निर्जित्य भवति सुवृत्ताभ्यां प्रत्युः प्रणति कठिनाभ्यां गिरिसुते विधिज्ञे जानुभ्यां विबुधकरि कुम्भद्वयमसि पराजेतुं रुद्रं द्विगुणशरगर्भौ गिरिसुते निषङ्गौ जङ्गेते विषमविशिखो भाडमकृता यदग्रे दृश्यन्ते दशसरफलाः पादयुगळी नखः ग्रच्छद्मानः सुरमकुटसाणैकनिशिताः श्रुतीनामूर्धानो ददति तव यौ शेखरतया मम दयया देहि चरणौ ययोः पाद्यं पादः पशुपतिजटाजूटतटिनी ययो लाक्षा लक्ष्मीररुणहरिचूडामणिरुचिः तव स्मै द्वन्द्वाय स्फटरुचिरसालक्तकवते असूयत्यत्यन्तं यदभिहननाय स्पृहयते पशूनामीशानः प्रमदवनकङ्केलितरवे मृषा कृत्वा गोत्रस्खलनमदवैलक्षणमितं ललाटे भर्तारं चरणकमले ताडयति ते चिरादन्तःशल्यं दहनकृतमुन्मूलितवता तुलाकोटिक्वाणैः किलिकिलितमीशानरिपुणा हिमानि हन्तव्यं हिमगिरिनिवासैकचतुरौ निशायां निद्राणां निशिचरमभागे च विशदौ वरं लक्ष्मीपात्रं श्रियमतिसृजन्तौ समयिनां सरोजं तत्पादौ जननि जयतः चित्रमिह किं पदं ते कीर्तीनां प्रपदमपदं देवि विपदां कथं नीतं सद्भिः कठिनकमटीकर्परतुलां कथं वा पाणिभ्यामुपयमनकाले पुरभिदा यदा दायन्यस्तं दृशदि दयमानेन मनसा नखेर्नाकस्त्रीणां करकमलसङ्कोचशिशिभिः तरूणां दिव्यानां हसत इव ते चण्डिचरणौ फलानि स्वस्तेभ्यः किसलयकराग्रेण ददतां दरिद्रेभ्यो भद्रां श्रियमनिसमह्नाय ददतौ ददाने दीनेभ्यः श्रियमनिसमासानुसदृशीम् अमन्दं सौन्दर्यप्रकरमकरन्दं विकिरति
तवास्मिन् मन्दारस्तबकसुभगे यातु चरणे निमज्जन्मज्जीवः करणचरणै षच्चरणताम् अतस्तेषां शिक्षां सुभगमणिमञ्जीररणितत् चलादाचक्षाणां चरणकमलं चारुचरिते गतास्ते मञ्चत्वं द्रुहिणहरिरुद्रेश्वरभृतः शिवः स्वच्छच्छाया कपटघटितप्रच्छतपटः त्वदीयानाभासं प्रतिफलनरागारुणतया शरीरी शृङ्गारो रस इव दृशां दोग्धिकुतुकम् अराळकेशेषु प्रकृतिसरला मन्दहसिते शिरीशाभाचित्ते दृशदुपलशोभाकुचतटे भृशं तन्वी मध्ये पृदुरुरसिजारोहविषये जगत्रातुं शम्भोर्जयति करुणा काचिदरुणा कलङ्कः कस्तूरी रजनिकरबिम्बं जलमयं कलाभिर्कर्पूरैर्मरकतकरण्डं निबिडितम् आत्वस्तद्भोगेन प्रतिदिनमिदं विधिर्भूयो भूयो निबिडयति नूनं तव कृते पुरारातेरन्तः पुरमसि ततः स्वश्चरणयोः सपर्या मर्यादा तरलकरणा नाम सुलभा तथा हेते नीताः शतमकमुखा सिद्धिमतुलां तव द्वारोपान्तः स्थितिभिरणिमाद्याभिरमराः कलत्रं वैधात्रं कति कति भजन्ते न कवयः श्रियो देव्याः को वा न भवति पतिहैकैरपि धनैः बाहुर्देवीं द्रुहिणगृहिणीम् आगमविदो हरेः पत्नीं पद्मां हरसहचरीमद्रितनयां कापि त्वं दुरधिगमनिस्सीममहिमा महामाया विश्वं भ्रमयसि परब्रह्ममहिषी कदा काले मातः कथय कलितालक्तकरसं पिबेयं विद्यार्थी तव चरण निन्ने जनजलं प्रकृत्या मूकानामपि च कविता कारणतया कदा दत्ते वाणी मुखकमलताम्बूलरसतां सरस्वत्या लक्ष्म्या विधिहरिसपत्नो विहरते रतेः पातिव्रत्यं शिथिलयति रम्येण वपुषा परानन्दाभिख्यं रसयति रसं तद्भजनवान् प्रदीपज्वालाभिर्दिवसकरनीराजनविधिः सुधासूतेश्चन्द्रोपलजललवैरर्घ्यरचना स्वकीयैरम्बोभिः सलिलनिधिसौहित्यकरणं त्वदीयाभिर्वाग्भिस्तव जननि वाचं स्तुतिरियं प्रदीपज्वालाभिर्दिवसकरनीराजनविधिः सुधासूतेश्चन्द्रोपलजललवैरर्घ्यरचना स्वकीयैरम्बोभिः सलिलनिधिसौहित्यकरणं त्वदीयाभिर्वाग्भिस्तव जननि वाचं स्तुतिरणम् इति श्री सौन्दर्यलहरी श्री गुरुचरणारविन्दार्पणमस्तु। निधे नित्यस्मेरे निरवधि गुणे निहिते निपुणे निराधारज्ञाने नियम परचित्तैकनिलये नियत्या निर्मुक्ते निखिल निगमां तस्तुतपदे निरातङ्के नित्ये निगमय मदीयां स्तुतिमिमाम्। मलभासितशोभितलिङ्गं जन्मजदुःखविनाशकारणं
అతంత్వా సత్యేన పరిశీచామి. అమృతమస్తు. మహాలక్ష్మీ మహాకాళి మహాసరస్వతి శ్రీ శ్రీ విజయ కనకదుర్గాదేవ్యై నమః. ధ్యాన్నిక సమయేత ధ్యాన చిత్రాన్న సహిత అమృతోపహార నారికేణ సకలోపహారం నైవేద్యం పరికల్పయామి. నమః. ప్రాణాపాన సమాన